విరజాజి పూలలో నా తల్లి దుర్గమ్మ వయ్యారంగా ఊగవమ్మ నా తల్లి దుర్గమ్మ వయ్యారంగా ఊగవమ్మ నా తల్లి దుర్గమ్మ చిన్నారి నా తల్లి ముందు రండి ముందు రండి उदोदिशवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः एत इषु शिवं तनु शिवं भवूति धनुः शिवा सर्व्याया तवदया नो रुद्रं मृण्या या आते रुद्रस्तिवा तनु घोरान् पावकासिनी तया नप्तनुवाशं तमया गिरिशन्ता विचैकशीः या विषं गिरिशन्तहस्ते विपर्यस्तवे शिवाम् गिरित्रतां कुरुमाहिं श्रीपुरुषं जगत् श्रियेन वचसा त्वा गिरिशाश्चावधामसि यथा नः सर्वमिद्गदक्षकं सुमना असतज्जवोजधिवत्ता प्रथमो दैवो विशिक् अहेगंश्च सर्वान्त्यं भयस्पर्धास्तयाधान्यः असौ यस्ताम्रौ अरुणौ धृष्टमिङ्गलः ये चे भागं रुद्राभितो दिक्षुः सता सहस्रसों वैशाखं हेदयीमहे असभ्यो वसत्पति नीलग्रीव विलोहिता उतैनं गोपा अदृसन्द्रसन्दहार्यः उतैनं विस्मा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढसे अधो ये अस्य सद्वानो हम तेभ्योऽन्तरं नमः प्रमुच्य धन्वनं स्वयं भयो नान्योर्यां यास्तदेहस्तुशरा भगवो अवदध्यनुस्सयं सहस्राक्षसतेषु दे विशेषशिल्याणाम्